कामेश्वरप्रेमरत्नमणिप्रतिपणस्तनी नाभ्यालवालरोमाणि लताफलकुचद्वयी लक्ष्यरोमलताधारदासमुन्नेय मध्यमा स्तनभारदळन्मध्यापट्टबन्धबलित्रया अरुणारुणकौसुम्भवस्त्रभास्वत्कटीतडी रत्नकिङ्गिनिकारम्यरशनाधामभूषिता कामेशज्ञातसौभाग्यमाधवोरुद्वयान्विता माणिक्यमकुडाकार जानुद्वयविराजिता इन्द्रगोपपरिक्षिप्तस्मरत्तोणाभजङ्गिका गूढगुल्भाकूर्मपृष्ठा जगिष्णुप्रभदान्विता नगदेदिति संचन्दनमज्जनतमो गुणा पदद्वयप्रभाजाल पराकृतसरोरुगा शिञ्जानमणिमञ्जीर मण्डितश्रीपदाम्बुजा मराळी मन्दगमना महालावण्यशेवती सर्वारुणानवद्याङ्गी सर्वाभरणभूषिता शिवकामेश्वराङ्गस्था शिवा स्वाधीनवल्लभा सुमेरुमध्यशृङ्गस्था श्रीमन्नगरनायिका चिन्तामणिगृहान्तस्था पञ्चब्रह्मासनस्थिता महापद्माडवी संस्था कदम्बवनवासिनी सुधासागरमध्यस्था कामाक्षी कामदायिनी देवर्षिगणसंकादस्तूयमानात्मवैभवा भण्डासुरवधोद्युक्ता शक्तिसेना समन्विता सम्वत्करी समारूढ सिन्धुरव्रजसेविता अश्वारूढाधिष्ठिताश्वकोटिकोटिभिरावृता चक्रराजरदारूढ सर्वायुधपरिष्कृता गेयचक्ररथारूढ मन्त्रिणी परिसेविता गिरिचक्ररथारूढ दण्डनाथा पुरस्कृता ज्वालामालिनिका क्षिप्तवग्निप्राकारमध्यका भण्डसैन्यवधोद्युक्ता शक्तिविक्रमहर्षिता नित्या पराक्रमाडोपनिरीक्षणसमुत्सुका भण्डपुत्रवधोद्युक्तबाला विक्रमनन्दिता मन्त्रिण्यम्बा विरचिता विशङ्कवधतोषिता।